अनुपपत्तेश्चायति अष्टमं सूत्रं तेषां मते किं सत्वरजस्तमो गुणाः परस्परं अंगांगिभावं आपन्नाः सन्तः साम्यभावं उत्सृज्य सृष्ट्यभिमुखाः भवन्ति इति। यदि परस्परं अंगांगिभावः भवेत् तर्हि तेषां स्वरूप प्रणाशः अंगीकर्तव्यः। तस्याम् अवस्थायाम् अनपेक्षस्वरूपाणां स्वरूपप्रणाशभयात् परस्परं प्रति अंगांगिभावः न उपपद्यते। यदि अंगांगिभावः भवेत् तर्हि स्वरूपस्य प्रणाशः एव भवेत्। बाह्यं यत्किमपि क्षोभयितृ विद्यते चेत् तत्र अंगांगिभावम् आपद्येरन्, परन्तु बाह्यस्य क्षोभयितुः कस्यचिदपि अभावात् गुणवैषम्यनिमित्तः महदादीनाम् उत्पादः इति साङ्ख्यानां यः अभ्युपगमः सोपि न वक्तव्यः। ते किं वदन्ति? अन्यथामितौ अन्यथानुमितौ च यशक्तिवियोगात्। ते एवम् अस्माभिः गुणाः परस्परम् अनपेक्षाः कूटस्थाः इति वयं न अङ्गीकुर्मः। चलं गुणवृत्तं, गुणानां स्वभावः चञ्चलं। यदि महदाद्याकारेण गुणानां अंगांगिभावः भवेत् तर्हि भवन्ति गुणाः। यतः साम्यावस्थायां सत्वरजस्तमो गुणाः तिष्ठन्ति किल, ते वैषम्य योग्या एव तत्र तिष्ठन्ति। काले वैषम्यम् आपद्यन्ते, यतः गुणानां वृत्तं चञ्चलम् इति अस्माभिरङ्गीक्रियते इति साङ्ख्याः वदन्ति। तदानीं को दोषः इत्युक्ते, एवमपि प्रधानस्य ज्ञशक्तिवियोगात् रचनानुपपत्त्यादयः पूर्वोक्ताः दोषाः तदवस्था एव। इत्युक्ते प्रधानस्य गुणानां साम्यावस्थातः प्रच्यवने वैषम्यो वैषम्य योग्याः भवन्ति इति ते वदन्ति किल, इदानीं वैषम्यम् अस्माभिः स्वीकर्तव्यम्, इदानीं साम्यं स्वीकर्तव्यम् इति ज्ञानं नास्ति तेषां गुणानाम्। अतः यशक्तेः वियोगात् कथम् एवं साम्यं विहाय वैषम्यं ते भजन्ते? यदि तेषामपि यशक्तिः अङ्गीक्रियते भवद्भिः, अस्ति तेषामपि ज्ञानम् अस्ति इत्युक्ते, तर्हि प्रधानकारणवादात् भवद्भिः ब्रह्मकारणवादे आगन्तव्यम्। यतः प्रधानकारणवादं विहाय अस्मि चेतनम् एकम् अनेकप्रपञ्चस्य जगतः उपादानम् इति ब्रह्मवादप्रसङ्गः, ब्रह्मवादः आपद्येत। अतः वैषम्योपमयोग्याः गुणाः इति यदि भवद्भिः अङ्गीक्रियते, साम्यावस्थायां वैषम्योपयोग्या अपि साम्यावस्थां भजन्ति, अपि च वैषम्यमपि आपद्यन्ते इति निरन्तरं वैषम्यम् अङ्गीकर्तव्यं भविष्यति इत्यतः प्रधानकारणवादः न समीचीनः इति भाष्यकारैः अत्र प्रतिपादितमस्ति। मया सामान्य विषुक्षया निवर्तन्ते अन्तरिक्षक्षितिक्षयात्।